कृष्णवरुणाद्याय रूपं योगाद्यनदासनं विरुदनप्रधाय रूपेशनप्रदायनं वेदविद्योः परमेश्वरी कालभूते विदनप्रदायिनी श्रीप्रत्ययङ्करे महादेवरूपिणी श्रीप्रत्ययङ्करे महादेवी श्रीप्रत्ययङ्करे महादेवी सरस्वती मायरूपं सर्वकार्यरूपिणी श्रीप्रत्ययङ्करे महादेवदायिनी श्रीप्रत्ययङ्करे कालाग्निदेवी श्रीमहाप्रत्ययङ्करे कालप्रत्ययङ्करे महादेवदायिनी शिववल्लभी योगी मादन्यायरूपिणी सरस्वती मायरूपं महादेवी महालक्ष्मी देववर्णरूपं महाकालरुद्रे भयङ्करी देवं वरुणरूपं सर्वरूपिणी महालक्ष्मी कालाग्निदेवं सर्वदोषं निवर्ताय रूपं श्रीवरभद्राय रूपिणी श्रीमहादेवी योगं महादेवदायिनी योगङ्कररूपिणी महादेवदाय रूपिणी मादरूपं सर्वदेवी योगाय श्रीप्रत्यङ्करे परिवर्धनाम् ॐ शिखद्रूपं मादनं सुभाशङ्कररूपिणी श्रीमादङ्गिनी देवदेवाय रूपिणी योगभैरवयोगं माधवरणायिनी देवी देवमाताः रूपिणी कृपानन्दो सुबाहिन्यप्रदहे विदाहिनी वेदकल्याणि शुभं मन्त्रयोगिनी।